ॐमित्यकाक्षरन् ब्रह्मा व्याहरन् मामनुस्मरन् यप्रयात्यजन् देहन् स याति परमागतम् अर्जुनोवाच आने ऋषिकेशतप्रिकीर्त्या जगत्प्रहर्ष्यत्यनुरज्यते च रक्षांस भीतानि दिशो सर्वे नमस्यन्ति च सिद्धसंहा सर्वतः पाणिपादन्तत् शिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठथे कवियङ्कुराणं मनुशास्तारं मणोरणीयासं मनुस्मृद्धे सर्वस्य धातारं चिन्त्य रूपम् आदित्यवर्णं तमसा परस्तात् ऊर्ध्वमूलम् अधाशाखम् अश्वत्थं मन् प्राहुर्वयं छन्दास्य प्रणान्यस्तन्वेदस्य वेदवित् वेद सर्वस्य चाहृदयसन्विष्टो मत्तः स्मृतज्ञानं पोहनं च वेदैश्च सर्वोऽर्हिमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं मन्मनाम्भवमद्भक्तो मद्याजीमानमस्कुरु मामेव यस्यै युक्तवम् आत्मानं परमातरम्